रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्थितपन्नगे अमरताडितदुन्दुभिः सुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरं प्रहरता करतालमनोहरम् तदवभग्नविभुग्नफणाघने गलितशोणितपाथसी फणिपतावसीदति सन्नतास्तदबलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुता त्वदनुभावविलीनहृदोहिता मुनिभिरप्यनवाप्यपतैस्तवैः नुनुबुरीश भवन्तमयन्त्रितम् फणिवधूगणभक्तिविलोकना प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युतजीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकं व्रजवारिधिमध्यगं फणिरिपूर्णकरोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैसमम् फणिवधूजनदत्तमणिव्रजा ज्वलितहारदुकूलविभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगता स्वजनैर्दिवसावधौ निशि पुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपिति तत्र भवच्चरणाश्रये दवकृशानुरुरुन्धसमन्ततः प्रभुदितानथ पालय पालये त्वदयदार्थरवान् पशुपालकान् अवितुमाशुपपातमहानलं किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णतयेव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदा हर हरे दुरितैः सह मे गदा।